नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे 12 राज्येषु प्रवर्तमानानां सर्वकलाशालानां व्याज सर्वकलाशालानाम् अनुक्रमणिकाः UGC संघेन निर्णीताः सन्ति। एतासु व्याज सर्वकलाशालासु प्रवेशनं न अभिलषणीयमिति UGC संघः निर्दिशति स्म। राजधान्यां दिल्लीराज्ये 12 सर्वकलाशालाः व्याजरूपेण प्रवर्तन्ते। उत्तरप्रदेशराज्ये 14 सर्वकलाशालाः, आन्ध्रा, केरल, कर्णाटक, गोवा, पोण्डिचेरी प्रभृतिषु 2 सर्वकलाशाले च व्याजरीत्या प्रवर्तन्ते। केरलराज्ये च कालिकट इंटरनेशनल इस्लामिक यूनिवर्सिटी ऑफ प्रोफेटिक मेडिसिन अथवा IIUPM कैंपस, पुनः सेंट जोनी सर्वकलाशाले च व्याज अनुक्रमणिकायाम् आगते स्तः। केंद्र राज्य सर्वकारयोः अङ्गीकारं विना प्रवर्तमानयोः अनयोः साक्ष्यपत्राणि उन्नतपठने ततः वृत्त्यर्थं च असाधुत्वेन वर्तेते इति अधिकृताः न्यवेदयन्। प्रणयातुराणां वैवाहिकविषये दुःखवार्तां कृत्वा गुजरात् सर्वकारः वधूवराणां मातृपितृभ्यां सम्मतं विवाहविषये निर्बन्धं भविष्यतीति व्यवहारं कृत्वा गुजरात् सर्वकारः विवाहपञ्जीकरण अधिनियमे समूलपरिवर्तनं कर्तुमेव गुजरात् सर्वकारः निश्चिकाय। एतदनुसृत्य पञ्जीकरणसमये वधूवरो विवाहविषयं मातृपितृभ्यां सम्मतमस्ति इति ज्ञापितव्यम्। अधिकृताश्च विवाहविषयं वधूवरयोः मातृपितृभ्यां ज्ञाने करणीयाश्च। निष्कलङ्काः निरालम्बाः बालिकाः जाले बन्धिताः भवन्ति इति हेतोः एव ईदृशकर्शनव्यवहारः करिष्यति इति गुजरात् राज्य उपमुख्यमन्त्री आभ्यन्तरमन्त्री च हर्ष सांघवी प्रस्तौति स्म। विवाह अपेक्षकैः तेषां मातृपितॄणां नामानि, गृहविलासानि, आधार कार्ड विशदांशाः, दूरवाणी संख्याश्च प्रदेयानि सन्ति। धन्यवादः।